ॐ इन्द्रश्रेष्ठानित्रविणानिधेहि चित्तिं दक्षस्य सुभगत्वमस्मे पूषं प्रजीणामरिष्टिं तनूनां स्वात्मानं वाचस्सुदिनत्वमह्नाम् ॐ इन्द्रश्रेष्ठानि श्रेष्ठानि द्रविणानि धेहि चित्तिं दक्षस्य सुभगत्वमस्मे सुभगत्वमिति सुभगत्वम् अस्मे इत्यस्मे पूषं प्रजीणामरिष्टिं तनूनां स्वात्मानं सुदिनत्वमह्नाम् सुदिनत्वमिति सुदिनत्वम् अह्नामित्यह्नाम् ॐ इन्द्रश्रेष्ठानि श्रेष्ठानीन्द्रेन्द्रश्रेष्ठानि श्रेष्ठानि द्रविणानि श्रेष्ठानि द्रविणानि धेहि द्रविणानि धेहि चित्तिं धेहि चित्तिं दक्षस्य चित्तिं दक्षस्य सुभगत्वं दक्षस्य सुभगत्वमस्मे अस्मे सुभगत्वमस्मे सुभगत्वमिति सुभगत्वम् अस्मे इत्यस्मे पूषं प्रजीणां पूषं प्रजीणामरिष्टिं अरिष्टिं तनूनामरिष्टिं तनूनां स्वात्मानं तनूनां स्वात्मानं वाचो वाचस्वात्मानं वाचः वाचस्सुदिनत्वं वाचो वाचस्सुदिनत्वम् सुदिनत्वमह्नामह्नां सुदिनत्वमह्नाम् सुदिनत्वमिति सुदिनत्वम् अह्नामित्यह्नाम् ॐ इन्द्रश्रेष्ठानि श्रेष्ठानीन्द्रेन्द्रश्रेष्ठानि द्रविणानि श्रेष्ठानि द्रेन्द्रश्रेष्ठानि द्रविणानि श्रेष्ठानि द्रविणानि श्रेष्ठानि द्रविणानि धेहि द्रविणानि श्रेष्ठानि द्रविणानि धेहि द्रविणानि द्रविणानि धेहि चित्तिं धेहि द्रविणानि धेहि चित्तिं
धेहि चित्तिं चित्तिं धेहि चित्तिं दक्षस्य चित्तिं धेहि चित्तिं दक्षस्य चित्तिं दक्षस्य चित्तिं दक्षस्य सुभगत्वं दक्षस्य चित्तिं दक्षस्य सुभगत्वम् दक्षस्य सुभगत्वं दक्षस्य सुभगत्वमस्मे अस्मे सुभगत्वं दक्षस्य सुभगत्वमस्मे सुभगत्वमस्मे अस्मे सुभगत्वमस्मे सुभगत्वमिति सुभगत्वम् अस्मे इत्यस्मे पोषं रजीणां पोषं रजीणामरिष्टिं रजीणां पोषं रजीणामरिष्टिं रजीणामरिष्टिं तनूनामरिष्टिं रजीणामरिष्टिं तनूनाम् अरिष्टिं तनूनामरिष्टिं तनूनां स्वात्मानं तनूनामरिष्टिं तनूनां स्वात्मानम् तनूनां स्वात्मानं तनूनां स्वात्मानं वाचो वाचस्वात्मानं तनूनां स्वात्मानं वाचः स्वात्मानं वाचो वाचस्वात्मानं वाचस्सुदिनत्वं वाचस्वात्मानं वाचस्सुदिनत्वम् सुदिनत्वं वाचो वाचस्सुदिनत्वमह्नां सुदिनत्वं वाचो वाचस्सुदिनत्वमह्नां सुदिनत्वमह्नां सुदिनत्वमह्नां सुदिनत्वमिति सुदिनत्वम् अह्नामित्यह्नाम् हरिः ॐ